रघुवंश महाकाव्यस्य प्रथम सर्गस्य अद्य वयं रघुवंश महाकाव्यस्य प्रथम सर्गस्य चतुर्थ श्लोकं पठिष्यामः। अस्मिन् श्लोके कवि कालिदासः पूर्वस्मिन् श्लोके यत् कथितं तत् पुनः एव प्रमाणयति। साहित्य समाजे एतत् उचितं नैव मन्यते यस्य वर्णनं पूर्वं कृतं परन्तु तस्य वर्णनं पुनः क्रियते, वारं वारं केनचित् कविना लेखकेन वा क्रियते, तदनुचितं मन्यते, उचितं नैव मन्यते। एतदर्थं स्वकीय स्पष्टतां वदति कवि कालिदासः अस्मिन् श्लोके। वर्णविषयस्य अपि चारुता भवति। वर्णविषयः इतोपि चारुमयः भवितुं शक्नोति। तत्तु निर्भरं वर्तते कवेः उपरि। यथा अस्मिन् श्लोके अहं पूर्वं एतस्य आशयम् एतदर्थम् अहं वक्तुं शक्नोमि यतोहि भावः कीदृशः वर्तते अस्मिन् श्लोके तावत् स्पष्टं करोमि। अथवा इति शब्देन महाकवि कालिदासेन अयं श्लोकः प्रारभ्यते। अथवा शब्दस्य प्रयोगः कुत्र क्रियते? तत्र एतस्य शब्दः प्रयोगः क्रियते यदा अस्माभिः एकं वाक्यम् उच्यते, पुनः यदि तस्य विकल्पः भवति तदा एव अस्माभिः किं क्रियते? अपरं वाक्यम् उच्यते। वयम् अपरं वाक्यं कथयामः। यदा वयं प्रथमं विकल्पं दद्मः तदा एव अग्रे किं कुर्मः? अथवा इति शब्दस्य प्रयोगं कुर्वन्तः अपरं वाक्यं कथयामः। अतः अथवा इति शब्दस्य प्रयोगः कालिदासेन कृतः। आशयः कः वर्तते अत्र भवद्भिः दृश्यताम्। आशयः एवमस्ति, रघुवंशे येषां नृपाणां चरितं कालिदासेन अत्र वर्ण्यते, तेषां नृपाणां चरितं पूर्वं कविभिः कृतं। तर्हि पुनः कालिदासेन किमर्थं क्रियते? तदेव स्पष्टयति कालिदासः। यदि कविभिः कृतम् इदानीम् अहं करोमि, किमर्थम् अहं करोमि? यतोहि यद् वर्णनं जातं तद् वर्णनस्य पुनः वर्णनं नोचितम् उक्तमस्ति साहित्ये। तत्र तु पुनरुक्तिदोषः। अत्र पुनरुक्तिदोषः न क्रियते कालिदासेन। तदर्थमेव अस्मिन् श्लोके तद्भावं स्वीकृत्य कालिदासः कथयति, निगदति। अथवा कृत्वा द्वारे वंशेऽस्मिन् पूर्वसूरिभिः मणौ वज्रसमुत्कीर्णे सूत्रस्यैवास्ति मे गतिः। सूत्रस्यैवास्ति मे गतिः। अन्वयः द्रष्टव्यः। अथवा यतोहि
पूर्वेण पूर्वश्लोकेन सह एतस्य श्लोकस्य सम्बन्धः वर्तते। एतदर्थम् अथवा इति शब्दस्य अथवा इति पदस्य प्रयोगः कृतः। अथवा इति शब्दस्य प्रयोगः इति पदस्य प्रयोगः कृतः। अतः अन्वये अथवा इति पदं पूर्वम् अस्माभिः आनेतव्यम्। अथवा अन्वये प्रथमं पदं भवति अथवा। पुनश्च पूर्वसूरिभिः कृतवाग्द्वारे अस्मिन् वंशे। कृतवाग्द्वारे वंशे अस्मिन्। कृतवाग्द्वारे इत्यत्र इति विशेषणपदं, तस्य विशेष्यमस्ति वंशे। वंशे इति विशेषणं, विशेष्यं वंशे इति विशेष्य, अतः कृतवाग्द्वारे इति विशेषणं। सर्वनामरूपेण समागतम् अपरं विशेषणम् अस्ति अस्मिन्। अतः अस्मिन् इति पदं वंशेन सह अतीव निकटतया सम्बद्धं वर्तते। एतदर्थं वंशे इति शब्दस्य पूर्वम् इति पदस्य पूर्वम् अस्मिन् इति पदस्य प्रयोगः समुचितः अस्ति। पुनश्च अस्मिन् इत्यत्र इत्यस्य पूर्वं कृतवाग्द्वारे एतस्य पदस्य प्रयोगः भवति। किमर्थं? यतोहि कृतवाग्द्वारे इति पदं विशेषणं पदं वर्तते। कस्य विशेषणं? वंशे इत्यस्य विशेषणम्। अतः वंशे इत्यस्य सर्वनामविशेषणं तत्र अस्मिन् अस्ति। अतः वंशे इत्यस्य पूर्वम् अस्मिन् इति पदस्य प्रयोगः करणीयः। पुनश्च पदस्य अस्मिन् इत्यस्य पूर्वम् इत्यस्मात् पूर्वं तत्र कृतवाग्द्वारे इत्यस्य पदस्य प्रयोगः करणीयः। अतः पूर्वसूरिभिः कृतवाग्द्वारे अस्मिन् वंशे। पुनश्च वज्र समुत्कीर्णे मणौ। वज्र समुत्कीर्णे मणौ। अत्र मणौ पश्यतु। मणौ तत्र विशेष्यपदं, तस्य विशेषणमस्ति वज्र समुत्कीर्णे। वज्र समुत्कीर्णे इति विशेषणपदम् और मणौ इति विशेष्यपदम्। अतः अत्र अवधानं दातव्यं। मणौ इति पदस्य पूर्वे तत्र वज्र समुत्कीर्णे इति पदस्य प्रयोगः उचितः। अतः वज्र समुत्कीर्णे मणौ इति अस्माभिः वक्तव्यम्। अग्रे सूत्रस्यैवास्ति मे गतिः। सूत्रस्य इव अस्ति, सूत्रस्य इव मे गतिः अस्ति इति अन्वयः अस्माभिः करणीयः। अत्र अन्वयस्य पूर्वम् अस्माभिः तत्र सन्धिपदं पूर्वं द्रष्टव्यम्। इदानीम् अहं सन्धिपदं न उक्तवान्। ये सन्धियुक्तानि पदानि कानि सन्ति, सन्धियुक्तानि पदानि कानि सन्ति एतदहं न उक्तवान्। पूर्वम् अन्वयस्य करणात् पूर्वम् अस्माभिः सन्धिपदयुक्तानि सन्धियुक्तपदानि अस्माभिः चेतव्यानि। पुनश्च विच्छेदः करणीयः, तदा एव अन्वये किं सारल्यं भवति। अतः अत्र
अथवा अथवा इत्यत्र नास्ति संधिः, कृतवाग्द्वारे इत्यत्रापि नास्ति। पुनश्च अत्र संधिः अस्ति यदा कृतवाक् द्वार, वाक् द्वार इत्यत्र संधि वर्तते। वाक् द्वार इति वाक् द्वार, झलां जशो अन्ते इति सूत्रेण तत्र जस्तु संधिः क्रियते। वंशेऽस्मिन्, वंशेऽस्मिन् अपि संधिः वर्तते। तत्र पूर्वं कः संधिः अस्ति? विसर्ग संधिः अस्ति। अत्र विसर्ग संधिः अस्ति यदा विच्छेदः क्रियते, पदविच्छेदः क्रियते, तदा एव वंशे अस्मिन्, वंशे अस्मिन्। अत्र वंशे अस्मिन् तत्र अस्माभिः विसर्गः संधि न वक्तुं शक्यते। अत्र पूर्वरूप संधि वर्तते, इङ्गः पदान्ता दचि। तर्हि अत्र पूर्वरूप संधि अस्ति। पूर्वसूर्य इत्यत्र नात्र संधि। मणो वज्र समुत्कीर्णे पृथक् पृथक् पदानि सन्ति। सूत्रस्यैवास्ति अत्र संधि वर्तते। सूत्रस्य इव अस्ति, अत्र यदा अस्माभिः विच्छेदः क्रियते तदा अस्माभिः त्रीणि पदानि लभ्यन्ते। प्रथमं पदमस्ति सूत्रस्य, द्वितीयं पदमस्ति इव, तृतीयं पदमस्ति अस्ति। सूत्रस्य इव अस्ति, सूत्रस्य इव अस्ति इति त्रीणि पदानि अस्माभिः विच्छेदे किं लभ्यन्ते। अत्र कीदृशः संधिः वर्तते? अत्र संधिः अस्ति अकः सवर्णे दीर्घः इति सूत्रेण सवर्ण दीर्घ संधि अर्थ वर्तते। अतः यदा अस्माभिः अन्वयः क्रियते तस्मिन् काले एव पदानां पृथक् कृत्वा न्यासः अपेक्षः भवति। एतदर्थमेव संधेः ज्ञानं पूर्वम् अस्माभिः कृत्वा तदनुगुणमेव अन्वयः करणीयः। अन्वये अस्माभिः एतस्य ध्यानं दातव्यम्। अत्र संधिपदं, संधियुक्तपदं किम्, एतस्य ज्ञानम् अस्माभिः करणीयम्। तदनुगुणमेव पदानां परिचयः। समस्तपदस्य ज्ञानम् आवश्यकम्। कानि कानि समस्तपदानि सन्ति पश्यन्तु। कृतवाग्द्वारे इति समस्तपदं, पूर्वसूर्वी इति समस्तपदं, वज्रसमुत्कीर्णे इति समस्तपदम्। अत्र त्रीणि पदानि समस्तपदानि सन्ति। प्रथमं पदम् अस्ति कृतवाग्द्वारे, द्वितीयं पदम् अस्ति पूर्वसूर्वी, तृतीयं पदम् अस्ति वज्रसमुत्कीर्णे। यदा समस्तपदं भवति, यत् समस्तपदं भवति तस्य अर्थस्य ज्ञानाय अस्माभिः विग्रहः कर्तव्यो भवति। अतः एतदर्थम् अत्र कृतवाग्द्वारे इत्यत्र कः समासः, इत्यत्र कः समासः अत्र अस्माभिः चिन्तनीयः। पश्यन्तु, पूर्वं तावत् अस्माभिः उक्तम् आसीत् यत् समस्तपदेपि एवं चिन्तनीयं, यदि समस्तपदं कस्यचित् अपरस्य पदस्य विशेषणरूपेण आगच्छति तदा एव अस्माभिः तत्र एवं चिन्तनीयं यत् तत्पदं किमस्ति, तत्पदं तस्मिन् पदे बहुव्रीहिः समासः वर्तते। यदि विशेषणरूपेण आगच्छति, पूर्वं तु अहं स्पष्टतया उक्तवान् किं, विशेषण
विशेष्य भाव संबंधः निश्चयेन अस्माभिः चिन्तनीयः। अत्र कृतवागद्वारे इति पदं समस्तपदं, परन्तु वंशे इति पदस्य विशेषणम्। अतः अस्मिन् पदे बहुव्रीहिः समासः। प्रायेण अन्य पदार्थ प्रधानो बहुव्रीहिः इति उच्यते वरदराजाचार्येण लघु सिद्धांत कौमुद्याम्। अतः अत्र कृतवागद्वारे इत्यस्य यदा अस्माभिः किं क्रियते, विग्रहः क्रियते, यदा विग्रहः अस्माभिः क्रियते तदा एव किं भवति, कृतं वाक् एव द्वारं, कृतं वाक् एव द्वारं, द्वारं यस्य, कृतं वाक् एव द्वारं यस्य सः कृतवाग् द्वारः तस्मिन् कृतवाग् द्वारे। कृतं वाक् एव द्वारं यस्य तत् कृतवाग् द्वारं तस्मिन् कृतवाग् द्वारे। कृतवाग् द्वारे कस्मिन्, वंशे। पुनश्च पूर्वसूरिभिः, पूर्वसूरिभिः इत्यत्र पूर्वश्चासौ सूरिः इति पूर्वसूरिः इत्यत्र कः समासः, कर्मधारय शब्दशः वर्तते। कर्मधारय समासे तत्र विशेषण विशेष्यस्य यत्र समासः भवति, विशेषण विशेष्ययोः यत्र समासः भवति तत्र उच्यते कर्मधारय समासः। अत्र पूर्व इत्यत्र पूर्व इति पदं सूरिपदस्य विशेषणम्। अतः पूर्वश्चासौ सूरिः पूर्वसूरिः। अत्र पुनश्च वज्रसमुत्कीर्णे, वज्रसमुत्कीर्णे इति पदमपि विशेषणपदम्। कस्य विशेषणं, मणौ इत्यस्य विशेषणम्। अतः मणौ वज्रसमुत्कीर्णे इति द्वयोः पदयोः लिंगवचन विभक्त्यनुसारेण समानता अस्ति। अर्थात एतयोः द्वयोः विशेषण विशेष्यभाव संबंधः वर्तते। अतः एते द्वे पदे परस्परं समाने स्तः एवं अस्माभिः चिन्तनीयम्। वज्रसमुत्कीर्णे इत्यत्र कः समासः, अहं कृतवाग्द्वारे इत्यस्मिन् पदे स्पष्टमुक्तवान्। अतः अत्रापि बहुव्रीहि समासः अस्माभिः उच्यते। वज्रसमुत्कीर्णे, वज्रेण वज्रसमुत्कीर्णे। अत्र वज्र इति समुत्कीर्णस्य साधनम्। अतः वज्रेण समुत्कीर्णः तस्मिन् यस्मिन्, वज्रेण समुत्कीर्णः तस्मिन् यस्मिन् सः वज्रसमुत्कीर्णः तस्मिन् वज्रसमुत्कीर्णे, या वज्रेण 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 समुत्कीर्णः यः सः वज्रसमुत्कीर्णः तस्मिन् वज्रसमुत्कीर्णे, वज्रेण समुत्कीर्णः यः सः वज्रसमुत्कीर्णः तस्मिन् वज्र
समुत्कीर्णे, वज्र समुत्कीर्णे मणौ इत्यस्य विशेषणम्। अतः मणौ इत्यत्र सप्तमी विभक्ति, एतदर्थमेव वज्र समुत्कीर्णे इत्यत्रापि सप्तमी विभक्ति वर्तते। इदानीं पदानां परिचयः अस्माभिः करणीयः। संधिपदं, संधियुक्तानि पदानि कानि, समस्त पदानि कानि, पुनश्च पदानां परिचयः। अथवा इति अव्ययम्। कृतवाग्द्वारे, कृतवाग्द्वारे यतोहि वंशस्य इदं पदं विशेषणम्, एतदर्थं वंशस्य, वंशे कीदृशं लिङ्गमस्ति? वंशे अस्ति, वंशे, वंशे इत्यस्मिन् पुल्लिङ्गः वर्तते, पुल्लिङ्गमस्ति, पुल्लिङ्ग शब्दः वर्तते वंशः। यतोहि पूर्वं कालिदासेन उक्तं, किमुक्तं भवद्भिः पठितमपि, क्व सूर्यप्रभवो वंशः। वंश शब्दस्य प्रयोगः कालिदासेन पूर्वं कृतम्। अत्रापि कालिदासेन वंश शब्दस्य प्रयोगः क्रियते। अत्र वंशे इत्यस्मिन् सप्तमी विभक्ति अस्ति, परन्तु प्रातिपदिकं किमस्ति? वंश शब्दः अस्ति। वंश शब्दः परिचयः कः? तत्र अजन्त पुल्लिङ्ग आकारान्त शब्दः वर्तते वंश शब्दः। यतोहि वंश शब्दस्य विशेषणं तत्र कृतवागद्वारमस्ति, कृतवागद्वारे इति पदं वर्तते। एतदर्थं समानलिङ्ग, समानवचन, समानविभक्ति, विभक्तीनाम् अस्माभिः अत्रापि चिन्तनं करणीयम्। वंशः, वंशे इति सप्तमी, कृतवागद्वारे इत्यत्रापि सप्तमी अस्ति। अतः समानविभक्ति, समानलिङ्ग, समानवचनस्य यदा व्यवस्था अस्ति, तथा एव कृतवागद्वारः, अत्रापि कृतवागद्वारे इत्यत्र प्रातिपदिकं कृतवागद्वार, इत्यत्र इत्यस्य परिचयः कः? अजन्त पुल्लिङ्ग आकारान्त शब्दः इति अस्माभिः एतस्य परिचयः करणीयः। रूपाणि रामवत् चलिष्यन्ति, कृतवागद्वारः, कृतवागद्वारौ, कृतवागद्वाराः। सप्तम्यां यथा रामे भवति तथा एव कृतवागद्वारे भवति। अतः कृतवागद्वारे वंशे, कृतवागद्वारे इत्यस्य परिचयः अस्माभिः कृतः। वंशे, वंशे इत्यत्र वंश, अहं तु इदानीम् उक्तवान्, अकारान् पुल्लिङ्ग, अजन्त अकारान् पुल्लिङ्ग शब्द, रामोत् एतस्य रूपाणि चलन्ति। यथा कविकालिदासेन पूर्वस्मिन् श्लोके अपि वंश शब्दस्य किं प्रयोगः कृतः। एतदर्थम् अत्रापि अस्माभिः अवधातव्यम्। अस्मिन्, अस्मिन् इत्यत्र इदं किं पदं? प्रातिपदिकम् इदम् अस्ति। इदं प्रातिपदिकमस्ति। इदम् इत्यस्य किमस्ति? सप्तम्यां विभक्तौ अस्मिन् भवति, पुल्लिङ्गे। अर्थात् इदं पदं सर्वनाम शब्दः, सर्वनाम शब्दः विशेषणवत् भवति। यतोहि यस्याः संज्ञायाः विशेषणं वदति तदनुगुणमेव तस्मिन् लिङ्गस्य निर्धारणं भवति। एतदर्थं वंश शब्दः पुल्लिङ्गे अस्ति। एतदर्थम् इदं शब्दः अपि पुल्लिङ्गे, पुल्लिङ्गे एव एतस्य प्रयोगः अत्र कृतः अस्ति। यथा अस्मिन्, इदं शब्दस्य त्रिषु लिङ्गेषु रूपाणि भवन्ति। पुल्लिङ्गे अयम्, इमौ, इमे, स्त्रीलिङ्गे इयम्, इमे, इमाः, नपुंसकलिङ्गे इदम्, इमे, इमाः। वंश शब्दः यतोहि पुल्लिङ्गे अस्ति, अतः इदं शब्दस्य
पुल्लिङ्गस्य प्रयोगः अत्र कृतः अस्ति। इदं शब्दस्य सप्तम्यां विभक्तौ अस्मिन् भवति, अतः वंशे वंशे अपि सप्तमी विभक्ति वर्तते। तो विशेषण विषय स्वभाव संबंध सर्वनामे अपि अस्माभिः अत्र चिन्तनीयः। पूर्वसूरिभिः अत्र शब्दः वर्तते पूर्वसूरि, प्रातिपदिक सूरि, सूरि पूर्वसूरि। तत्र कविवत् एतस्य रूपाणि चलन्ति। अत्र सप्तमी, अत्र तृतीया विभक्तेः बहुवचने एतत् शब्दः, एतत् पदं वर्तते। मणौ वज्र समुत्कीर्णे, मणौ प्रातिपदिकं मणि, मणि परिचयक इकारान्त पुल्लिंग शब्दः, तस्य रूपाणि कवि इव चलन्ति, अर्थात् कवौ एतदर्थं मणौ भवति। वज्र समुत्कीर्णे, वज्र समुत्कीर्णे इत्यत्रापि मणौ इत्यस्य विशेषणम् अस्ति, मणौ इत्यस्य पदस्य विशेषणम् अस्ति। अतः या विभक्ति मणौ अस्ति सा एव विभक्तिः वज्र समुत्कीर्णे अपि अस्ति। या यद्वचनं मणौ अस्ति तद्वचनं वज्र समुत्कीर्णे अस्ति। यल्लिङ्गं मणौ अस्ति तल्लिङ्गं वज्र समुत्कीर्णे अस्ति। अतः यत् परिचयः अस्माभिः मणौ इत्यस्य उक्तः, सः एव परिचयः वज्र समुत्कीर्णे इति पदस्यापि अस्ति। अर्थात् वज्र समुत्कीर्णे इत्यत्र प्रातिपदिकं वज्र समुत्कीर्ण, परिचयः अजन्त अकारान् पुल्लिंग शब्दः, एतस्यपि रूपाणि नामवत् चलन्ति। वज्र समुत्कीर्णः, वज्र समुत्कीर्णो, वज्र समुत्कीर्णाः, वज्र समुत्कीर्णं, वज्र समुत्कीर्णो, वज्र समुत्कीर्णान्, एतानि रूपाणि चलन्ति। यतोहि मणौ सप्तमी अस्ति, एतदर्थं विशेषणभावेन अत्र जब वज्र समुत्कीर्णे इत्यत्रापि सप्तमी विभक्ति वर्तते। सूत्रस्य अति प्रसिद्धः शब्दः वर्तते। अत्र किमस्ति, सूत्रस्य प्रातिपदिकं किमस्ति, सूत्र। अत्र अजन्त आकारान्त नपुंसकलिङ्ग शब्दः वर्तते। अजन्त आकारान्त नपुंसकलिङ्ग शब्दः वर्तते। अस्य रूपाणि फलवत् चलन्ति। फलं फले फलानि, सूत्रं सूत्रे सूत्राणि। अत्र फल शब्दस्य यथा षष्ठी विभक्तौ फलस्य भवति, तथा एव सूत्रपदस्य अपि षष्ठी विभक्तौ किं भवति, रूपं सूत्रस्य भवति। अतः एतस्य परिचयः अस्माभिः अद्य इदानीं ज्ञातः। इव समानवाची शब्दः वर्तते। इव इति समानवाची पदमस्ति। उपमायाम् उपमालङ्कारे एतस्य प्रयोगः क्रियते। अस्ति, अस् भुवि धातुः अस्ति। अस् भुवि धातोः वर्तमाने लट् लकारे प्रथम पुरुषस्य एकवचने एव रूपं भवति अस्ति। अस्ति स्तः सन्ति, अस्ति स्तः स्थ, अस्मि स्वः स्मः। अर्थात अस्ति अस्भुवि धातोः लट् लकारस्य प्रथम पुरुषस्य एकवचने रूपं भवति अस्ति। मे इत्यत्र अस्मत् शब्दस्य षष्ठी विभक्तौ मम भवति। मम विकल्पार्थे तत्र मे भवति। मा नौ नः द्वितीया विभक्तौ, पुनश्च चतुर्थे मे नौ नः, षष्ठी विभक्तौ मे नौ नः। अतः षष्ठी विभक्तौ किं भवति, अस्मत् शब्दस्य षष्ठी विभक्तौ रूपमस्ति, षष्ठी विभक्तेः रूपमस्ति मे। गति इत्यस्य कः परिचयः? गति इत्यस्य परिचयः वर्तते इकारान्त
अजंत इकारांत स्त्रीलिंग शब्दः। अजंत इकारांत स्त्रीलिंग शब्दः अस्ति। यथा मतिः इत्यस्य रूपाणि चलन्ति, तथा एव गति इति शब्दस्य रूपाणि चलन्ति। अत्र गतिः शब्दः प्रथमा विभक्तौ वर्तते। अत्र प्रथमा विभक्तौ गतिः शब्दः अस्ति, अतः गतिः शब्दः अस्य वाक्यस्य, अस्य सम्पूर्णवाक्यस्य कर्ता अस्ति इति अस्माभिः चिन्तनीयम्। गतिः गम्रि धातोः किं भवति? स्त्रियाम् इक्तिम् इति सूत्रेण तिन् प्रत्ययः क्रियते यदा, तदा गतिः भवति। तदा गति भवति स्वादिकार्ये कृते सति, तदा एव गतिः इति पदम् अस्माभिः ज्ञायते। समेषां पदानां परिचयम् अस्माभिः इदानीं स्वीकृतं। तदनन्तरं कारक परिचयः अस्माभिः करणीयः। विभक्तेः ज्ञानं यदा भवति तदा तदनन्तरमेव अस्माभिः किं क्रियते? पदानाम् अन्वये विशेषतया न्यासं कृत्वा पुनः कारकमाध्यमेन तस्य अर्थः अस्माभिः स्वीक्रियते। अत्र पूर्वसूरिभिः अथवा पूर्वसूरिभिः कृतवाग्द्वारे अस्मिन् वंशे इति मुख्यवाक्यस्य, अत्र मुख्यवाक्यं किम्? मुख्यवाक्यं किमस्ति? वाक्यं भवद्भिः ज्ञायते वा? वाक्यं किम्? पदं, पदस्य अर्थः भिन्नः, शब्दस्य अर्थः भिन्नः, वाक्यस्य अर्थः भिन्नः भवति। यथा महर्षि पाणिनिना पदस्य लक्षणं सुप्तिगन्तं पदम् इति उक्तम्। साहित्यकारेण चन्द्रालोककारेण पदस्य लक्षणं चन्द्रालोके अतीव सरलं निगदितम्। विभक्त्यन्तं पदम् अतीव बहु प्रसंगपूर्णा इयं परिभाषा अस्ति। विभक्त्यन्तं पदम् तद्व्यूहोर्थ समाप्तितः, अर्थात यस्मिन् शब्दे विभक्तिः भवति स शब्दः पदवाच्यः भवति। पुनश्च तेषां पदानां यत्र व्यूहः भवति तद्व्यूहः यदि अर्थं पूर्णरूपेण स्वकीयं समापयति तदा एव वाक्यं भवति। पदं किं? विभक्त्यन्तं पदं। क्वचिदपि भवान् पदस्य ज्ञानं यदि कर्तुं शक्नोति तदा एव एतस्य परिभाषा चिन्तनीया। पदं किं? विभक्त्यन्तं पदम्। सम्यक्? विभक्त्यन्तं पदं विभक्तौ, विभक्तिः अन्तौ यस्य तत् विभक्त्यन्तम्। यदि विभक्त्यन्तं पदम् इति चन्द्रालोककारेण जयदेवेन उक्तं तर्हि एतस्य आशयः वर्तते
विभक्तिः अन्ते यस्य तत् विभक्त्यन्तं किमस्ति पदम्। अतः पदस्य लक्षणं भवद्भिः चिन्तनीयम्। वाक्यं किं भवति? तत् व्यूहोर्थ समाप्तितः, अर्थात पदानां यत्र व्यूहः समूहः भवति और स्वकीयम् अर्थं समापयति, स्वकीयम् अर्थं समापयति, तदा एव भवति वाक्यम्। अत्र अस्मिन् वाक्ये अत्र किम् अन्वयः अस्माभिः कृतः? अब इदानीम् अस्माकं पार्श्वे वाक्यम् आगतम्। यतोहि पदानां समूहः अस्ति, पदानां समूहः अस्ति, अर्थं समापयति न वा समापयति, एतदर्थं यदा अस्माभिः अर्थः क्रियते तदा एव वाक्यस्य ज्ञानं भवति। इदं वाक्यं भवितुं शक्नोति वा न शक्नोति, एतदर्थमेव अर्थज्ञानस्य आवश्यकता भवति। यतोहि चन्द्रालोकारेण तद्व्यूहोर्थ समाप्तितः इति उक्तं चन्द्रालोके। अतः वाक्यार्थ अर्थात अर्थज्ञानानन्तरमेव एव अस्माभिः वक्तुं शक्यते अयं पदानां समूहः वाक्य वाच्यः अस्ति न वा। सम्यक्? अतः अथवा पूर्वसूर्भिः कृतवाग्द्वारे अस्मिन् वंशे वज्रसमुत्कीर्णे मणौ इव, मणौ सूत्रस्य इव मे गतिः अस्ति। मुख्य वाक्यमत्र मे गतिः अस्ति, मे गतिः अस्ति। मे गतिः कीदृशी वस्तु अस्ति? सूत्रस्य इव अस्ति। सूत्रे किं भवति? वज्र समुत्कीर्णे मणौ सूत्रस्य इव अस्ति। हितस्य कस्य विषये? वंशे। कस्य वंशे? अस्मिन्। कस्मिन् वंशे? अस्मिन् वंशे, सूर्यवंशे। सूर्यवंशे किं जातं? पूर्वसूर्भिः कृतवाग्द्वारे, पूर्वसूर्भिः कृतवाग्द्वारे वंशे। कथं भूते वंशे? अस्मिन् वंशे। कथं भूते वंशे? कृतवाग्द्वारे अस्मिन् वंशे। केन? कैः प्रेरितैः? कैः? तर्हि पूर्वसूर्भिः। अर्थात अस्मिन् अन्वये एव मुख्यवाक्यं मे गतिः अस्ति। अन्यानि यानि पदानि समागतानि सन्ति तानि पदानि एव एतस्य वाक्यस्य पूरकाणि सन्ति। एतदर्थमेव मे गतिः अस्ति इति मुख्यवाक्यं। पुनः अन्यानि यानि पदानि सन्ति तानि पदानि मे गतिः अस्ति इत्यस्य अर्थस्य पूरकाणि सन्ति। अतः अस्माभिः एवम् अर्थः अत्र स्वीकरणीयः। पूर्व अथवा विकल्पार्थे पूर्वसूर्भिः, पूर्वसूर्भिः प्राचीनैः विद्वद्भिः, प्राचीनैः विद्वद्भिः किं कृतं? कृतवाग्द्वारे, कृतं वाक्येव द्वारं, कृतवाग्द्वारे कृत विहित वाक् काव्य द्वारे प्रवेशे, अर्थात विहित काव्य प्रवेशे या कृत वर्णने, विहित वर्णने। अस्मिन् एतस्मिन्, अस्मिन् किमर्थम् उच्यते? इदमस्ति सन्निकृष्टे। इदं वर्णनं क्रियते चेत् इदं वर्णनं
इदानीं कालिदासेन क्रियते, यदा क्रियते तदा एव एतद् वर्णनं कालिदासस्य समीपे, कालिदासस्य समीपं वर्तते। एतदर्थम् इदमस्ति सन्निकृष्टे, सन्निकृष्टार्थे इदं शब्दस्य प्रयोगः। अतः अस्मिन् इत्यस्य प्रयोगः, इत्यस्य व्याख्या कथं करणीया? अस्मिन् एतस्मिन् वंशे कुले न, अथवा कृतवाग्द्वारे, है ना, कृतवर्णने, अस्मिन् एतस्मिन् वंशे कुले। सम्यक्। परन्तु केन कृतं वर्णनं? पूर्वसूर्भिः। अतः पूर्वसूर्भिः एतस्य प्रयोगः पूर्वं करणीयः। पूर्वसूर्भिः, पूर्वसूर्भिः कृतवाग्द्वारे, पूर्वसूर्भिः कृतवाग्द्वारे। पूर्वसूर्भिः इत्यस्य व्याख्या कथं? पूर्व प्राचीन, सूर्भिः विद्वद्भिः, कृतवाग्द्वारे कृतवर्णने, अस्मिन् एतस्मिन् वंशे कुले, कुले। वज्र समुत्कीर्णे, वज्र भवति मणिवेधक यंत्रम, मणिवेध वेध वेधक यंत्रम भवति, या मणिवेधक सूची, तत्र भवति वज्रम। तो वज्र समुत्कीर्णे मणिवेधक यंत्र, यंत्र विद्धे, मणौ, मणि इत्यस्य अर्थः रत्न, मणौ रत्ने, सूत्रस्य इव, सूत्रस्य इव, तंतुः इव, तंतुः इव मे मम कालिदासस्य गतिः संचारः स्थितिः वर्तते अस्ति। अस्य श्लोकस्य व्याख्या यदा अस्माभिः क्रियते, शब्दशः व्याख्या यदा क्रियते अथवा विकल्पार्थे, पूर्वसूरिभिः प्राचीन विद्वद्भिः, प्राचीन विद्वद्भिः कालिदासी कालिदास, प्राचीन विद्वद्भिः वाल्मीक्यादि कविभिः, कृतवाग्द्वारे कृतवर्णने, अस्मिन् एतस्मिन् वंशे कुले, वज्र समुत्कीर्णे मणि वेधक सूची विद्धे, मणौ रत्ने, सूत्रस्य इव तंतुः इव मे कालिदासस्य गतिः स्थितिः अस्ति वर्तते। अयम् अर्थः अस्ति, इयं व्याख्या अस्ति। पुनश्च अस्माभिः सरलार्थः, सरलार्थः का अर्थात अत्र कालिदासः कथयति कि प्राचीन काले, यानी मत्तः पूर्वं वाल्मीक्यादयः कवयः रघुकुले समुत्पन्नानां राज्ञां वर्णनं कृतम्, परन्तु कृतम् इदानीम् अहमपि एतस्य वर्णनं करोमि, परन्तु तैः कृतात् वर्णनात् मया कृतं वर्णनं भिन्नमस्ति। उपमालङ्कारमाध्यमेन एतद् भावं स्पष्टीकरोति कालिदासः। कीदृशः भेदः अस्ति द्वयोः? पूर्वैः प्राचीनैः
वाल्मीक्यादि विद्वांसैः निगदितं कुलस्य मंडनम, कुलस्य वर्णनं कृतं मयापि क्रियते। भेदः का भेदः अयम् अस्ति यदा रत्नः भवति, रत्नं भवति, मणिः भवति, रत्नं भवति, रत्नानि इतस्ततः विकीर्णानि सन्ति। रत्नेषु छिद्रमपि अस्ति, परन्तु रत्नानि इतस्ततः विकीर्णानि सन्ति। तो तादृशी शोभा रत्नानां मणीनां न भवति। कदाचित् एकं सूत्रं नीत्वा तेषां मणीनां तस्मिन् सूत्रे नियोजनं कृत्वा यदा अस्माभिः क्रियते तदा तन्नियोजनं मालायारूपेण स्पष्टीभवति, ज्ञायते। यदा सा माला कयाचित् स्त्रिया धार्यते तदा एव तस्याः शोभा वर्धते। अतः विकीर्णानां मणीनां सूत्रमाध्यमेन एकस्मिन् स्थले यदा नियोजनं भवति तदा एव तद्रूपं मालायाः रूपेण स्पष्टीभवति। तन्माला किं भवति? विकीर्णानां मणीनां क्रमन्यासः, क्रमपूर्वक एक न्यासः भवति, तदा एव माला निर्मिता भवति। सा माला अतीव स्पष्टा सुंदरा च दृश्यते। एतदर्थं यैः पूर्वैः विद्वद्भिः, वाल्मीक्यादि विद्वद्भिः रघुकुले समागतानां राज्ञां वर्णनं यत् कृतं तद् वर्णनम् अतीव विशालं वर्तते, अतीव विकीर्णं वर्तते। अहं किं करोमि? अहं तेषां वर्णनम् इतस्ततः यैः वाल्मीक्यादिभिः कृतम्, अन्यैश्च कविभिः कृतं, तो तेषां वर्णनं नीत्वा पुनः क्रमशः तेषाम् एकस्मिन् स्थले क्रमशः तेषां वर्णनम् अस्माभिः अत्र क्रियते। अयमेव भेदः अस्ति पूर्वैः प्राचीनैः विद्वद्भिः कृतात् वर्णनात् और मम वर्णनेन सह। तो द्वयोः एषः एव भेदः अस्ति। अयम् इमं भावं कथयति कालिदासः। तो भवन्तः भी दृष्टवन्तः, अतीव विशिष्टः अर्थः अस्ति अस्य श्लोकस्य, कि यदि साहित्येपि पश्यन्तु, साहित्येपि यत् किमपि उक्तं यदि तत् समाजाय पर्याप्तं नास्ति, तत्स्वरूपं स्पष्टं न भवति, तो कश्चिदपि जनः, कश्चिदपि विद्वान् किं कर्तुं शक्नोति? तस्य स्वरूपस्य स्पष्टीकरणाय पुनः सः प्रणयति, वक्तुं शक्नोति, प्रस्तोतुं शक्नोति। अतः एतस्मात् श्लोकात् एतद् स्पष्टं जायते। भवद्भिः अर्थः स्वीकृतः। कालिदासः अत्र निगदति कि पूर्वैः वाल्मीक्यादि ऋषिभिः कविभिः यद् वर्णनं कृतं, रघुकुलचरितानां, रघुकुलराज्ञां यद् वर्णनं कृतं तद् वर्णनम् अस्माभिः अपि क्रियते। परन्तु भेदः एवम् अस्ति यत्र यदि पूर्वैः
वाल्मीकियादि ऋषिभिः यदि मणयः दत्ताः तर्हि मम अयं प्रयासः सूत्रम् इव अस्ति। यथा सूत्रेण तत्र विकीर्णानां मणीनाम् एकस्मिन् स्थले सञ्चयः भवति, सञ्चये सत्येव तद्रूपं मालायाः रूपं निगद्यते। अतः अत्र मालायाः रूपं कार्यं करोति कालिदासः। परन्तु पूर्वैः यैः विद्वद्भिः रघुकुले समागतानां राज्ञां वर्णनं कृतं तत्तु अतीव विशालं विकीर्णम् इतस्ततः विकीर्णमस्ति। अतः तेषां सञ्चयं कृत्वा पुनः एकस्मिन् स्थले वर्णनं कालिदासः यत् कृतवान् तदेव भेदः वर्तते पूर्व सूर्वैः कृतेभ्यः वर्णनेभ्यः। इदानीम् अस्माभिः किं करणीयम्? अत्रापि अस्माभिः अलङ्कारस्य चिन्तनं करणीयम्। अलङ्कारः यदा उपमा उपमान उपमयोः समानता दीयते तदा एव उपमालङ्कारः। उपमालङ्कारे अत्र सूत्रस्य इव अत्र वज्रसमुत्कीर्णे वज्रमणिवेधक यन्त्रमाध्यमेन उत्कीर्ण कृतछिद्र मणौ सूत्रस्य इव इत्यत्र इव पदेन अत्र उपमालङ्कारः द्योत्यते। अतः अस्मिन् श्लोके उपमालङ्कारः अस्ति। अस्मिन् श्लोके छन्दः अनुष्टुप्। तो अस्माभिः काव्य सौन्दर्यम् अपि चिन्तनीयम्। काव्य सौन्दर्ये तत्र छन्दसः अलङ्कारस्य पुनश्च रसस्य अपि चिन्तनं करणीयम्। रसस्य चिन्तनं तत्र पूर्वम् अस्माभिः उक्तं शृङ्गारतः शान्तरसपर्यन्तम् अस्माभिः रसस्य अपि गणना करणीया भवति। अलङ्कारस्य अपि चर्चा करणीया। पुनश्च छन्दसः तो प्रथमे सर्गे एव अनुष्टुप् छन्दसः प्रयोगः लभ्यते। अलङ्कारस्य अस्मिन् सर्गे उपमालङ्कारस्य आधिक्यं दृश्यते। उपमालङ्कारस्य आधिक्यं भवद्भिः दृश्यताम्। प्रथमे श्लोके उपमालङ्कारः वर्तते, पुनश्च द्वितीये श्लोके तृतीये श्लोके अपि उपमालङ्कारः वर्ण्यते। द्वितीये श्लोके विषमालङ्कारः कुत्र भवति? एकं पदम् एकं वाक्यं यदुच्यते तद्वाक्यस्य एव विपरीतार्थकः यदा उच्यते, द्वितीयं विपरीतार्थकं वाक्यम् उच्यते तदा भवति विषमालङ्कारः। तो द्वितीये श्लोके विषमालङ्कारः, तृतीये श्लोके उपमालङ्कारः। तदनुगुणमेव चतुर्थे श्लोके अपि उपमालङ्कारस्य वर्णनं उपमालङ्कारस्य प्रयोगः कविकालिदासेन कृतः। एतदर्थं स्पष्टं भवति उपमा कालिदासस्य भारवेरर्थगौरवम्। उपमा कालिदासस्य एषा पङ्क्ति अत्र अस्माभिः चत्वारः श्लोकाः पठिताः। चतुर्षु श्लोकेषु त्रिषु श्लोकेषु उपमालङ्कारस्य प्रयोगः लभ्यते। उपमालङ्कारस्य प्रयोगः लभ्यते और कालिदासेन वर्ण्यते। अतः उपमायां कीदृशी प्रीतिः वर्तते कालिदासस्य, अतः एतैः त्रिभिः श्लोकैः स्पष्टिः भवति। छन्दसः ज्ञानम् अस्माभिः पूर्वं कारितं। भवन्तः सर्वे एतस्य छन्दसः ज्ञानं पुनश्च तस्य प्रयोगः करणीयः।
अत्रापि अनुष्टुप् छन्दः अस्ति न वा? एतस्य ज्ञानं पुनः करणीयम्। अस्माभिः पूर्वं तु कृतम्, अपूर्वं यत् कृतं तस्य अभ्यासः अग्रिम श्लोके अस्ति न वा? अग्रिम श्लोके अस्ति तद् अपि अस्माभिः चिन्तनीयम्। अद्य ये अस्यां कक्षायां ये सम्बद्धाः सन्ति, ये युक्ताः सन्ति, तान् अहं पृच्छामि सम्प्रति। इदानीं प्रष्टुं शक्नोमि वा? हरि ओम्। हरि ओम्। हरि ओम्। जी जी आचार्य जी। हरि ओम्। हाँ श्रूयते आचार्य जी, श्रूयते। आम् महोदय। आम् आम् आमाम्। अनुष्टुप् छन्दसः कस्मिन् अर्थे प्रयोगः क्रियते? कश्चित् वक्तुं शक्नोति वा? कस्मिन् प्रसंगे अनुष्टुप् छन्दसः कस्मिन् प्रसंगे प्रयोगः क्रियते? हरि ओम्। अहं तत्र प्रथमे एव श्लोके वागर्थाविव सम्पृक्तो इत्यत्र अहम् उक्तवान्, पाठितवान्, अनुष्टुप् छन्दसः कस्मिन् प्रसंगे भवति? अनुष्टुप् छन्दसः प्रयोगः कस्मिन् प्रसंगे भवति? नमो नमः। श्लोक प्रसंगे भवति। श्लोक यः पद्यः लघु पद्यः अस्ति तत्र अनुष्टुप् छन्दः प्रयोगः क्रियते। यथा रामायण महाभारत गीता मध्ये अनुष्टुप् छन्दः प्रयोगः। किं नाम भवत्याः? मम नाम गायत्री। गायत्री। गायत्री भवती सुष्ठु उक्तवती, किन्तु प्रथमे एव श्लोके अहम् उक्तवान् आसम्, अनुष्टुप् छन्दसः प्रयोगः यदा कथायाः संक्षेपीकरणाय भवति, यदा कविः विस्तृत कथायाः संक्षेपीकरोति तदा एव अनुष्टुप् छन्दसः प्रयोगः भवति। अर्थात् भवन्तः भवत्यश्च सर्वदैव एवं मनसि स्थापयन्तु यत् अनुष्टुप् छन्दसः प्रयोगः कस्मिन् प्रसंगे भवति? कथायाः संक्षेपीकरणाय, वंश विवर्णनाय। सम्यक्? आम् महोदय। आम्। तो एतयोः द्वयोः अर्थयोः न्यासः मस्तिष्के भवतां समीषां स्यात्। सम्यक्? महोदय सम्यक्, धन्यवादः। हाँ गायत्री, भवती वदतु अनुष्टुप् छन्दसः लक्षणं किम्? आम्, श्लोके षष्ठं गुरुगेयं सर्वत्र लघु पंचमं द्विचतुयोपादयोर्ह्रस्वं सप्तमं दीर्घमन्ययोः। सम्यक्, उत्तमम्। अन्ययोः इत्यत्र कः अर्थः? अत्र अन्ययो दीर्घ अर्थात दीर्घ सप्तमं यः सप्तमम् अक्षरं भवति सः दीर्घः भवति। आमाम्। कस्य पदस्य? अनुष्टुप् छन्दसः कयोः पदयोः सप्तमः वर्णः दीर्घः भवति?
हाँ, द्वितीय चतुर्थ चरणयोः। न न न द्वितीय चतुर्थ चरणयोः तु सप्तमः अक्षरः सप्तमः वर्णः तु लघु भवति। क्षम्यतां महोदय, पंचम चतुर्थ न नहीं, पंच प्रथम तृतीययोः। हाँ, सम्यक्, प्रथम तृतीययोः। एवमेव अन्ययोः इति शब्दस्य एतदर्थं तु अहम् एकं श्लोकं तत्र एवमेव पाठयामि, समयः दीयते अत्र एतदर्थमेव। अतः स्पष्टतया शृण्वन्तु, पुनश्च अभ्यासं कुर्वन्तु और कक्षाम् आगत्य अन्ते च प्रश्नान् कुर्वन्तु। यत् पठितं पूर्वं तस्य अभ्यासः, पुनः पुनः अभ्यासः, और ये श्लोकाः मया पाठिताः ते सर्वे श्लोकाः कंठस्थीकरणीयाः। ते सर्वे श्लोकाः कंठाग्रे भवन्तु। न चत्वारः श्लोकाः सन्ति, चत्वारः श्लोकाः कंठस्थीकरणीयाः न, तदा एव लाभः। पुनश्च प्रश्नाः यदा वयम् अवगच्छामः तदा एव प्रश्नाः भवन्ति। यदा वयं न पठामः न अवगच्छामः तदा प्रश्नाः न भवन्ति। प्रश्नानां स्थितिः तदा भवति ये जनाः अवगच्छन्ति, ये जनाः वारं वारं पठन्ति, तदा एव प्रश्नानाम् उत्पत्तिः भवति। एवं कीदृशं सञ्जातं, कथम् एतस्य प्रयोगः अस्माभिः कर्तुं शक्यते, एवमेव प्रश्नाः भवन्ति। सम्यक्? अस्ति कस्यचित् मनसि कश्चन प्रश्नः? आम्, हरि ओम्। हरि ओम्। आम्, नमो नमः। अहं छन्दसः विषये किमपि विशेष पुस्तकस्य नाम ज्ञातुम् इच्छामि। छन्दसः यस्मिन् विषये पुस्तके वृत्तरत्नाकरः। वृत्तरत्नाकरः। और धन्यवादः। छन्दो विंशतिः। आम्, इतोपि अस्ति वा? वृत्तरत्नाकर अतीव प्रसिद्धं पुस्तकम् अस्ति, केदार भट्टेन लिखितम्। आम्। सम्यक्। आम्, धन्यवादः। आम्।